श्री गणेशाय नमः। अथ श्री बगलामुखी कवचम्। श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर। इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो। वैरीनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरव उवाच। कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे। पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। विनियोगः। ॐ अस्य श्री बगलामुखी कवचस्य नारद ऋषि अनुष्टुप् छन्दः। श्री बगलामुखी देवता लंबीजां ऐं कीलकां पुरुषार्थचतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदये काक्षरी परा। ॐ ह्रीं ॐ मे ललाटे च बगला वैरिनाशिनी। गदाहस्ता सदा पातु मुखं मे मोक्षदायिनी। वैरिजिह्वान्धरा पातु कण्ठं मे बगलामुखी। उदरं नाभिदेशं च पातु नित्यं परात्परा। परात्परपरा पातु मम गुह्यां सुरेश्वरी। हस्तौ चैव तथा पातु पार्वती परिपातु मे। विवादे विषमे घोरे संग्रामे रिपुसङ्कटे पीताम्बरधरा पातु सर्वाङ्गं शिवनर्तकी। श्रीविद्यासमयो पातु मातङ्गी दुरिता शिवा। पातु पुत्रं सुता चैव कलत्रां कालिका मम। पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा। सन्देहि बगला देव्याः कवचं मन्मुखोदितं। नैव देयममुख्याय सर्वसिद्धिप्रदायकं। पठनात् धारणाद्यस्य पूजनात् वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेत् बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः। वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेद्वा पाठयेत्तु यः। तस्य सर्वार्थसिद्धिः स्याद्भक्तियुक्तस्य पार्वती। श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर। इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो। वैरीनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरव उवाच। कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे। पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। विनियोगः। ॐ अस्य श्री बगलामुखी कवचस्य नारद ऋषि अनुष्टुप् छन्दः। श्री बगलामुखी देवता लंबीजां ऐं कीलकां पुरुषार्थचतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदये काक्षरी परा। ॐ ह्रीं ॐ मे ललाटे च बगला वैरिनाशिनी। गदाहस्ता सदा पातु मुखं मे मोक्षदायिनी। वैरिजिह्वान्धरा पातु कण्ठं मे बगलामुखी। उदरं नाभिदेशं च पातु नित्यं परात्परा। परात्परपरा पातु मम गुह्यां सुरेश्वरी। हस्तौ चैव तथा पातु पार्वती परिपातु मे। विवादे विषमे घोरे संग्रामे रिपुसङ्कटे पीताम्बरधरा पातु सर्वाङ्गं शिवनर्तकी। श्रीविद्यासमयो पातु मातङ्गी दुरिता शिवा। पातु पुत्रं सुता चैव कलत्रां कालिका मम। पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा। सन्देहि बगला देव्याः कवचं मन्मुखोदितं। नैव देयममुख्याय सर्वसिद्धिप्रदायकं। पठनात् धारणाद्यस्य पूजनात् वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेत् बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः। वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेद्वा पाठयेत्तु यः। तस्य सर्वार्थसिद्धिः स्याद्भक्तियुक्तस्य पार्वती। श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर। इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो। वैरिनाशकरं दिव्यं सर्वाशुभविनाशनं। शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरव उवाच। कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे। पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। विनियोगः। ॐ अस्य श्री बगलामुखी कवचस्य नारद ऋषि अनुष्टुप् छन्दः। श्री बगलामुखी देवता लं बीजं ऐं कीलकं पुरुषार्थचतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदयेकाक्षरी परा। ॐ ह्रीं ॐ मे ललाटे च बगला वैरिनाशिनी। गदाहस्ता सदा पातु मुखं मे मोक्षदायिनी। वैरिजिह्वान्धरा पातु कण्ठं मे बगलामुखी। उदरं नाभिदेशं च पातु नित्यं परात्परा। परात्परपरा पातु मम गुह्यं सुरेश्वरी। हस्तौ चैव तथा पातु पार्वती परिपातु मे। विवादे विषमे घोरे संग्रामे रिपुसङ्कटे पीताम्बरधरा पातु सर्वाङ्गं शिवनर्तकी। श्रीविद्यासमयो पातु मातङ्गी दुरिता शिवा। पातु पुत्रं सुता चैव कलत्रां कालिका मम। पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा। सन्देहि बगला देव्याः कवचं मन्मुखोदितं। नैव देयममुख्याय सर्वसिद्धिप्रदायकं। पठनात् धारणाद्यस्य पूजनात् वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेत् बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः। वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेद्वा पाठयेत्तु यः। तस्य सर्वार्थसिद्धिः स्याद्भक्तियुक्तस्य पार्वती। श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर। इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो। वैरिनाशकरं दिव्यं सर्वाशुभविनाशनं। शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरव उवाच। कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे। पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। विनियोगः। ॐ अस्य श्री बगलामुखी कवचस्य नारद ऋषि अनुष्टुप् छन्दः श्री बगलामुखी देवता लंबीजां ऐं कीलकां पुरुषार्थचतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदये काक्षरी परा। ॐ ह्रीं ॐ मे ललाटे च बगला वैरिनाशिनी। गदाहस्ता सदा पातु मुखं मे मोक्षदायिनी। वैरिजिह्वान्धरा पातु कण्ठं मे बगलामुखी। उदरं नाभिदेशं च पातु नित्यं परात्परा। परात्परपरा पातु मम गुह्यां सुरेश्वरी। हस्तौ चैव तथा पातु पार्वती परिपातु मे। विवादे विषमे घोरे संग्रामे रिपुसंकटे पीताम्बरधरा पातु सर्वांगं शिवनर्तकी। श्रीविद्यासमयो पातु मातङ्गी दुरिता शिवा। पातु पुत्रं सुता चैव कलत्रां कालिका मम। पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा। सन्देहि बगला देव्याः कवचं मन्मुखोदितं। नैव देयममुख्याय सर्वसिद्धिप्रदायकं। पठनात् धारणाद्यस्य पूजनात् वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेत् बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः। वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेद्वा पाठयेत्तु यः। तस्य सर्वार्थसिद्धिः स्याद्भक्तियुक्तस्य पार्वती। श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर। इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो। वैरिनाशकरं दिव्यं सर्वाशुभविनाशनं। शुभदां स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरव उवाच। कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे। पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। विनियोगः। ॐ अस्य श्री बगलामुखी कवचस्य नारद ऋषि अनुष्टुप् छन्दः श्री बगलामुखी देवता लंबीजां ऐं कीलकां पुरुषार्थचतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदये काक्षरी परा। ॐ ह्रीं ॐ मे ललाटे च बगला वैरिनाशिनी। गदाहस्ता सदा पातु मुखं मे मोक्षदायिनी। वैरिजिह्वान्धरा पातु कण्ठं मे बगलामुखी। उदरं नाभिदेशं च पातु नित्यं परात्परा। परात्परपरा पातु मम गुह्यां सुरेश्वरी। हस्तौ चैव तथा पातु पार्वती परिपातु मे। विवादे विषमे घोरे संग्रामे रिपुसंकटे पीताम्बरधरा पातु सर्वांगं शिवनर्तकी। श्रीविद्यासमयो पातु मातङ्गी दुरिता शिवा। पातु पुत्रं सुता चैव कलत्रां कालिका मम। पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा। सन्देहि बगला देव्याः कवचं मन्मुखोदितं। नैव देयममुख्याय। सर्वसिद्धिप्रदायकम्। पठनात् धारणाद्यस्य पूजनात् वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेत् बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः। वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेद्वा पाठयेत्तु यः। तस्य सर्वार्थसिद्धिः स्याद्भक्तियुक्तस्य पार्वती। श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर। इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो। वैरीनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरव उवाच। कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे। पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। विनियोगः। ॐ अस्य श्री बगलामुखी कवचस्य नारद ऋषि अनुष्टुप् छन्दः। श्री बगलामुखी देवता लंबीजां ऐं कीलकां पुरुषार्थचतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदये काक्षरी परा। ॐ ह्रीं ॐ मे ललाटे च बगला वैरिनाशिनी। गदाहस्ता सदा पातु मुखं मे मोक्षदायिनी। वैरिजिह्वान्धरा पातु कण्ठं मे बगलामुखी। उदरं नाभिदेशं च पातु नित्यं परात्परा। परात्परपरा पातु मम गुह्यां सुरेश्वरी। हस्तौ चैव तथा पातु पार्वती परिपातु मे। विवादे विषमे घोरे संग्रामे रिपुसङ्कटे पीताम्बरधरा पातु सर्वाङ्गं शिवनर्तकी। श्रीविद्यासमयो पातु मातङ्गी दुरिता शिवा। पातु पुत्रं सुता चैव कलत्रां कालिका मम। पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा। सन्देहि बगला देव्याः कवचं मन्मुखोदितं। नैव देयममुख्याय सर्वसिद्धिप्रदायकं। पठनात् धारणाद्यस्य पूजनात् वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेत् बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः। वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेद्वा पाठयेत्तु यः। तस्य सर्वार्थसिद्धिः स्याद्भक्तियुक्तस्य पार्वती। श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर। इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो। वैरीनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरव उवाच। कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे। पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। विनियोगः। ॐ अस्य श्री बगलामुखी कवचस्य नारद ऋषि अनुष्टुप् छन्दः। श्री बगलामुखी देवता लंबीजां ऐं कीलकां पुरुषार्थचतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदये काक्षरी परा। ॐ ह्रीं ॐ मे ललाटे च। बगला वैरिनाशिनी। गदाहस्ता सदा पातु मुखं मे मोक्षदायिनी। वैरिजिह्वान्धरा पातु कण्ठं मे बगलामुखी। उदरं नाभिदेशं च पातु नित्यं परात्परा। परात्परपरा पातु मम गुह्यां सुरेश्वरी। हस्तौ चैव तथा पातु पार्वती परिपातु मे। विवादे विषमे घोरे संग्रामे रिपुसङ्कटे पीताम्बरधरा पातु सर्वाङ्गं शिवनर्तकी। श्रीविद्यासमयो पातु मातङ्गी दुरिता शिवा। पातु पुत्रं सुता चैव कलत्रां कालिका मम। पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा। सन्देहि बगला देव्याः कवचं मन्मुखोदितं। नैव देयममुख्याय सर्वसिद्धिप्रदायकं। पठनात् धारणाद्यस्य पूजनात् वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेत् बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः। वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेद्वा पाठयेत्तु यः। तस्य सर्वार्थसिद्धिः स्याद्भक्तियुक्तस्य पार्वती। श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर। इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो। वैरिनाशकरं दिव्यं सर्वाशुभविनाशनं। शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरव उवाच। कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे। पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। विनियोगः। ॐ अस्य श्री बगलामुखी कवचस्य नारद ऋषि अनुष्टुप् छन्दः। श्री बगलामुखी देवता लंबीजां ऐं कीलकां पुरुषार्थचतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदये काक्षरी परा। ॐ ह्रीं ॐ मे ललाटे च बगला वैरिनाशिनी। गदाहस्ता सदा पातु मुखं मे मोक्षदायिनी। वैरिजिह्वान्धरा पातु कण्ठं मे बगलामुखी। उदरं नाभिदेशं च पातु नित्यं परात्परा। परात्परपरा पातु मम गुह्यां सुरेश्वरी। हस्तौ चैव तथा पातु पार्वती परिपातु मे। विवादे विषमे घोरे संग्रामे रिपुसङ्कटे पीताम्बरधरा पातु सर्वाङ्गं शिवनर्तकी। श्रीविद्यासमयो पातु मातङ्गी दुरिता शिवा। पातु पुत्रं सुता चैव कलत्रां कालिका मम। पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा। सन्देहि बगला देव्याः कवचं मन्मुखोदितं। नैव देयममुख्याय सर्वसिद्धिप्रदायकं। पठनात् धारणाद्यस्य पूजनात् वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेत् बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः। वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेद्वा पाठयेत्तु यः। तस्य सर्वार्थसिद्धिः स्याद्भक्तियुक्तस्य पार्वती। श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर। इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो। वैरीनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरव उवाच। कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे। पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। विनियोगः। ॐ अस्य श्री बगलामुखी कवचस्य नारद ऋषि अनुष्टुप् छन्दः श्री बगलामुखी देवता लंबीजां ऐं कीलकां पुरुषार्थचतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदये काक्षरी परा। ॐ ह्रीं ॐ मे ललाटे च बगला वैरिनाशिनी। गदाहस्ता सदा पातु मुखं मे मोक्षदायिनी। वैरिजिह्वान्धरा पातु कण्ठं मे बगलामुखी। उदरं नाभिदेशं च पातु नित्यं परात्परा। परात्परपरा पातु मम गुह्यां सुरेश्वरी। हस्तौ चैव तथा पातु पार्वती परिपातु मे। विवादे विषमे घोरे संग्रामे रिपुसङ्कटे पीताम्बरधरा पातु सर्वाङ्गं शिवनर्तकी। श्रीविद्यासमयो पातु मातङ्गी दुरिता शिवा। पातु पुत्रं सुता चैव कलत्रां कालिका मम। पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा। सन्देहि बगला देव्याः कवचं मन्मुखोदितं। नैव देयममुख्याय सर्वसिद्धिप्रदायकं। पठनात् धारणाद्यस्य पूजनात् वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेत् बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः। वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेद्वा पाठयेत्तु यः। तस्य सर्वार्थसिद्धिः स्याद्भक्तियुक्तस्य पार्वती। श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर। इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो। वैरीनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरव उवाच। कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे। पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। विनियोगः। ॐ अस्य श्री बगलामुखी कवचस्य नारद ऋषि अनुष्टुप् छन्दः श्री बगलामुखी देवता लंबीजां ऐं कीलकां पुरुषार्थचतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदये काक्षरी परा। ॐ ह्रीं ॐ मे ललाटे च बगला वैरिनाशिनी। गदाहस्ता सदा पातु मुखं मे मोक्षदायिनी। वैरिजिह्वान्धरा पातु कण्ठं मे बगलामुखी। उदरं नाभिदेशं च पातु नित्यं परात्परा। परात्परपरा पातु मम गुह्यां सुरेश्वरी। हस्तौ चैव तथा पातु पार्वती परिपातु मे। विवादे विषमे घोरे संग्रामे रिपुसङ्कटे पीताम्बरधरा पातु। सर्वाङ्गं शिवनर्तकी। श्रीविद्यासमयो पातु मातङ्गी दुरिता शिवा। पातु पुत्रं सुता चैव कलत्रां कालिका मम। पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा। सन्देहि बगला देव्याः कवचं मन्मुखोदितम्। नैव देयममुख्याय सर्वसिद्धिप्रदायकम्। पठनात् धारणाद्यस्य पूजनात् वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेत् बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः। वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेद्वा पाठयेत्तु यः। तस्य सर्वार्थसिद्धिः स्याद्भक्तियुक्तस्य पार्वती। श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर। इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो। वैरिनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरव उवाच। कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे। पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। विनियोगः। ॐ अस्य श्री बगलामुखी कवचस्य नारद ऋषि अनुष्टुप् छन्दः। श्री बगलामुखी देवता लंबीजां ऐं कीलकां पुरुषार्थचतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदये काक्षरी परा। ॐ ह्रीं ॐ मे ललाटे च बगला वैरिनाशिनी। गदाहस्ता सदा पातु मुखं मे मोक्षदायिनी। वैरिजिह्वान्धरा पातु कण्ठं मे बगलामुखी। उदरं नाभिदेशं च पातु नित्यं परात्परा। परात्परपरा पातु मम गुह्यां सुरेश्वरी। हस्तौ चैव तथा पातु पार्वती परिपातु मे। विवादे विषमे घोरे संग्रामे रिपुसङ्कटे पीताम्बरधरा पातु सर्वाङ्गं शिवनर्तकी। श्रीविद्यासमयो पातु मातङ्गी दुरिता शिवा। पातु पुत्रं सुता चैव कलत्रां कालिका मम। पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा। सन्देहि बगला देव्याः कवचं मन्मुखोदितम्। नैव देयममुख्याय सर्वसिद्धिप्रदायकम्। पठनात् धारणाद्यस्य पूजनात् वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेत् बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः। वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेद्वा पाठयेत्तु यः। तस्य सर्वार्थसिद्धिः स्याद्भक्तियुक्तस्य पार्वती। श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर। इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो। वैरिनाशकरं दिव्यं सर्वाशुभविनाशनं शुभदं स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरव उवाच। कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे। पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। विनियोगः। ॐ अस्य श्री बगलामुखी कवचस्य नारद ऋषि अनुष्टुप् छन्दः। श्री बगलामुखी देवता लं बीजं ऐं कीलकं पुरुषार्थचतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदये काक्षरी परा। ॐ ह्रीं ॐ मे ललाटे च बगला वैरिनाशिनी। गदाहस्ता सदा पातु मुखं मे मोक्षदायिनी। वैरिजिह्वान्धरा पातु कण्ठं मे बगलामुखी। उदरं नाभिदेशं च पातु नित्यं परात्परा। परात्परपरा पातु मम गुह्यां सुरेश्वरी। हस्तौ चैव तथा पातु पार्वती परिपातु मे। विवादे विषमे घोरे संग्रामे रिपुसङ्कटे पीताम्बरधरा पातु सर्वाङ्गं शिवनर्तकी। श्रीविद्यासमयो पातु मातङ्गी दुरिता शिवा। पातु पुत्रं सुता चैव कलत्रां कालिका मम। पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा। सन्देहि बगला देव्याः कवचं मन्मुखोदितं। नैव देयममुख्याय सर्वसिद्धिप्रदायकं। पठनात् धारणाद्यस्य पूजनात् वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेत् बगलामुखीं पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः। वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेद्वा पाठयेत्तु यः। तस्य सर्वार्थसिद्धिः स्याद्भक्तियुक्तस्य पार्वती। श्रुत्वा च बगला पूजां स्तोत्रं चापि महेश्वर। इदानीं श्रोतुमिच्छामि कवचं वद मे प्रभो। वैरिनाशकरं दिव्यं सर्वाशुभविनाशनं। शुभदां स्मरणात् पुण्यं त्राहि मां दुःखनाशनं। श्रीभैरव उवाच। कवचं शृणु वक्ष्यामि भैरवी प्राणवल्लभे। पठित्वा धारयित्वा तु त्रैलोक्ये विजयी भवेत्। विनियोगः। ॐ अस्य श्री बगलामुखी कवचस्य नारद ऋषि अनुष्टुप् छन्दः। श्री बगलामुखी देवता लं बीजं ऐं कीलकं पुरुषार्थचतुष्टये जपे विनियोगः। शिरो मे बगला पातु हृदये काक्षरी परा। ॐ ह्रीं ॐ मे ललाटे च बगला वैरिनाशिनी। गदाहस्ता सदा पातु मुखं मे मोक्षदायिनी। वैरिजिह्वान्धरा पातु कण्ठं मे बगलामुखी। उदरं नाभिदेशं च पातु नित्यं परात्परा। परात्परपरा पातु मम गुह्यां सुरेश्वरी। हस्तौ चैव तथा पातु पार्वती परिपातु मे। विवादे विषमे घोरे संग्रामे रिपुसङ्कटे पीताम्बरधरा पातु सर्वाङ्गं शिवनर्तकी। श्रीविद्यासमयो पातु मातङ्गी दुरिता शिवा। पातु पुत्रं सुता चैव कलत्रां कालिका मम। पातु नित्यं भ्रातरं मे पितरं शूलिनी सदा। सन्देहि बगला देव्याः कवचं मन्मुखोदितं। नैव देयममुख्याय सर्वसिद्धिप्रदायकं। पठनात् धारणाद्यस्य पूजनात् वाञ्छितं लभेत्। इदं कवचमज्ञात्वा यो जपेत् बगलामुखीं। पिबन्ति शोणितं तस्य योगिन्यः प्राप्य सादराः। वश्ये चाकर्षणे चैव मारणे मोहने तथा महाभये विपत्तौ च पठेद्वा पाठयेत्तु यः। तस्य सर्वार्थसिद्धिः स्याद्भक्तियुक्तस्य पार्वती।